ओ नमः शिवाय नमस्कार सोमवार सोमवारसीमध्ये श्रवणकरत आहत शिवस्तुति नमस्तुभ्यं भगवते शङ्कराय महात्मने जगदुत्पत्तिविनाशाणां हेतवे मोक्षहेतवे सर्वदेवादिदेवाय पार्वतीपतये नमः ऋषियोगी मुनीन्द्राणां त्वमेव परमागति ब्रह्माण्डगोलके देव दयालुनां त्वमग्रणी अत एवलं पीतं त्वया हालाहलं विषं गङ्गाधरमहादेव महादेव चन्द्रालङ्कृतमस्तक परमेश्वर मां पाहि भयं वारय वारय सर्वपापं प्रशमय सर्वतापं निवारय दुःखं हर हराशेषं मृत्युं विद्रावय धृतं स्तुतिं कर्तु न मे शक्तिस्तव वागत्यगोचर देहि सत्सङ्गतिं बकि निश्चलं त्वयि शङ्कर सर्वारिष्टं परिहर विनाशय दारिद्रं हर सर्वेश सर्वान् कामान् प्रपूरय मुखे नाम दृशरूपं हृदये त्वत्पदाम्बुजं ममास्तु मे नमः साम्ब प्रसन्नो भव सर्वदा त्वदर्शनविधिज्ञाने न भक्तिस्त्वयिमे हृदि अथाप्यनुग्रहाणेश केवलं दययोद्धर